इति त्वैरसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिका कमितुरम्बिका कानने समेत्य भवता समं निशि निषेव्य दिव्योत्सवं सुखं सुषुपुरग्रसीत् व्रजपमुग्रनागस्तदा समुन्मुखमथोल्मुखैः अभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतम् बभौ स च निजां तनुं समुपसाद्य वैद्याधरीम् सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहम् मुनीन् क्वचिदपाहसम् तैह मां वधुर्व्याहसम् भवत्पदसमर्पणाद् अमलतां गतोऽस्मीत्यसौ स्तुवन्निजपदं ययो व्रजपदं च गोपामुदा कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारधनदानुगः सखिलशङ्खचूडो बला अतिद्रुतमनुद्रुतः त्वमथ मुक्तनारीजनम् रुरोजितशिरोमणिं हलभृते च तस्या ददाः दिनेषु च सुहृज्जनैः सह वनेषु लीलापरम् मनोभवमनोगरम् रसितवेणुनादामृतम् भवन्तममरीदृशाम् अमृतपारणादायिनम् विमुच्य विचिन्त्य किल नालपन् विहरता पिता गोपिकाः भोजराजभृतकस्त्वता कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिररुष्टनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोत जगति धृतिहारी मूर्तिमेष बृहतीं प्रददानः पङ्क्तिमाशु परिघूर्ण्य पशूनां छन्दसां निजमवापभवन्तम् तुङ्गशृङ्गमुखमाश्वभियन्तम् सङ्गृह्यरभसादभियन्तम् भद्ररूपमपि दैत्यमभद्रम् मर्दयन्नमदयः सुरलोकम् चित्रमद्य भगवन् वृषघातात् सुस्थिराजनि वृषस्थितिरुर्व्याम् वर्धते च वृषचेतसि भूयात् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षराणि परिधावत दूरम् वीक्ष्यतामयमिहोक्ष विभेदी इत्थमात्तः सितैः सह गोपैः गेहगस्त्वमववात पुरेश नारायण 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 नारायण